ङ्गशनिश्चाय नमः शनिस्तोत्र नमः कृष्णाय नीलाय क्षितिकण्ठनिभाय च नमः कालाग्निरूपाय वृतान्ताय च वै नमः नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभयाकृते नम पुष्कलगात्राय स्थूलरोमयत तवै नमः नमो दीर्घाय शुष्काय कालदंष्ट नमोस्तु ते नमस्ते कोटराक्षाय दुर्निरीक्षाय वै नमः नमो घोराय रौद्राय भीषणाय कपालिने नमस्ते सर्वभक्षाय बलिमुख नमोऽस्तु ते सूर्यपुत्र नमस्ते भास्करे भयदाय च ृष्टे नमस्ते स्तु संवर्तक नमस्तु ते नमो मन्दगते तुभ्यं निशिशाय नमस्तुते ते तपसादग्धदेहाय नित्यं योगरतायच च नमो नित्यं सुधाताय तृप्ताय च वै नमः ज्ञानचक्षुर्नमस्ते स्तु कश्यपात्मजसू तुष्टो ददासि वैराज्यं हृष्टो हर्षि तत्क्षणात् देवसुरमनुषाश्च सिद्धविद्याधरोरगा त्वया विलोकिताः सर्वे नाशं यान्ति समूलताः कुरु मे सौरे वारदो भववास्करे एवं स्तुतः सदा सौरिर्ग्रहराजो महाबलः